प्रियन्ते अस्मभमे वरस्य नृतभाध्यापे अभिप्रेहि दक्षिणतो भावामेधा वृत्तानि जङ्घन बभूरि जहामीते धरणं मध्वो अग्रमुभावोपां स्वप्रथमाभिभावा त्वया मन्या शरथामारुजन्तो हर्षमानासो धृतामारुत्वः तिग्मेषावायुधा संशिशाना अभिप्रयन्तु अग्निरूपाः अग्निरेव मन्यात्शितः सहस्रसेनानीर्नः सहुरे होतयेधि हत्वा यजत्रोन्विभाय स्वेदो गामिमानो विमृधो सहस्रमन्या अभिमातिमस्मे रुजन् वृणन् ब्राह्मणन् वेहि शत्रून् उग्रन् देवाजोऽनन्वारुरुद्धे वशीवसन्नयस एकजत्वम् एको बहो नामासि मन्यवीलितो विसंयुधये संशीषाधि अगत्तरुत्वया जुजाभयञ्जुमन्तम् घोषम् विजयाय कर्महे विजयसकृन्द्रायुवानवप्रभो अस्माकम् मन्यो अधिपा भवेह प्रियन्ते नाम सुहरे गृणीमसि विद्मादमत्संयता बभूथा आभूत्यादहजा वज्रदाय गजः बिभर्ष्य विभूत उत्तारम् कृत्वा नामन्यासमेध्येधि महाधनस्य पुरुहृद संसृजे संसृष्टम् धनामुभयो समाग्रेणमस्मभ्यम् दत्ता वरुणश्च मन्योः भियन्नधानाहृदायेष शत्रावः पराजितासा अपनिलायन्ताम् धन्वानागा धन्वानाजिञ्जाये मधन्वानाभीव्रा समलोजयेमा धनुःशत्रारपगामङ्ग्राणादि धन्वाना सर्वा प्रदिशोजयेमा शान्ता पृथिवी शिवमन्तरिक्षं ज्योर्नो देव्यभायन्नो अस्तु शिवादिशः प्रदिशा उद्दिशा नापो विश्वतः परिपान्तु सर्वतः शान्तिः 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 संसृष्टम् धनम् धनम् संसृष्टम् संसृष्टम् धनामुभयमुभयम् धनम् संसृष्टम् संसृष्टम् धनामुभयम् संसृष्टमिति संसृष्टम् धनामुभयमुभयम् धनम् धनामुभयम् समाकृतम् समाकृतमुभयम् धनम् धनामुभयम् समाकृतम् उभयम् समाकृतम् समाकृतमुभयमुभयम् समाकृतमस्मभ्यमस्मभ्यम् समाकृतमुभयमुभयम् समाकृतमस्मभ्यम् समाकृतमस्मभ्यमस्मभ्यम् समाकृतम् समाकृतमस्मभ्यम् दत्ताम् दत्तामस्मभ्यम् समाकृतम् समाकृतमस्मभ्यम् दत्ताम् समाकृतमिति समाकृतम् अस्मभ्यम् दत्ताम् दत्तामस्मभ्यमस्मभ्यम् दत्ताम् वरुणो वरुणो दत्तामस्मभ्यमस्मभ्यम् दत्ताम् वरुणः दत्ताम् वरुणो वरुणो दत्ताम् दत्ताम् वरुणश्च वरुणो दत्ताम् दत्ताम् वरुणश्च
वरुणश्च वरुणो वरुणश्च मन्युर्मन्युश्च वरुणो वरुणश्च मन्युः च मन्युर्मन्युश्च च मन्युः मन्युरिति मन्युः भियं दधाना दधाना भियं भियं दधाना हृदयेषु हृदयेषु दधाना भियं भियं दधाना हृदयेषु दधाना हृदयेषु हृदयेषु दधाना दधाना हृदयेषु शत्रावः शत्रावः हृदयेषु दधाना दधाना हृदयेषु शत्रावः हृदयेषु शत्रावः शत्रावः हृदयेषु हृदयेषु शत्रावः पराजिताः पराजिताः शत्रावः हृदयेषु हृदयेषु शत्रावः पराजिताः शत्रावः पराजिताः पराजिताः शत्रावः शत्रावः पराजिताः अपराजिताः शत्रावः शत्रावः पराजिताः पराजिताः अपराजिताः पराजिताः अपनिन्नपराजिताः पराजिताः अपनि पराजिताः इति पराजिताः अपनिन्यपापनिलायन्ता लयन्तान्यपापनिलायन्ता निलायन्तान् लयन्तां निलायन्तां लयन्तामिति लयन्तां फाल्गुने मासि पूर्णायाम् उत्तरक्षेन्दुवासरे गोविन्दराजो भगवान् प्रादुराशे महामुने श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। गोविंद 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 हरि गोविंद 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 गोविंद
ಹರೇ ಶ್ರೀನಿವಾಸ. ವಾಮನ ಭಾರ್ಗವನೇ ಬಾರೋ, ರಾಮ ಕೃಷ್ಣನೇ ಬಾರೋ. ವಾಮನ ಭಾರ್ಗವನೇ ಬಾರೋ, ರಾಮ ಕೃಷ್ಣನೇ ಬಾರೋ. ಹೇಮದಿಂಬೌಧನೇ ಬಾರೋ, ಹೇಮದಿಂಬೌಧನೇ ಬಾರೋ. ಸ್ವಾಮಿ ಕಲ್ಕಿನಿ ಬಾರೋ, ಸ್ವಾಮಿ ಕಲ್ಕಿನಿ ಬಾರೋ. ವಾರಯ್ಯ ವೆಂಕಟರಮಣ ಭಾಗ್ಯದಾನಿನೇ. ವಾರಯ್ಯ ವೆಂಕಟರಮಣ ಭಾಗ್ಯದಾನಿನೇ.
गुरु मध्यापतिये मारो वरद केशवने मारो गुरु मध्यापतिये मारो वरद केशवने मारो परमात्मा लीने मारो परमात्मा लीने मारो श्री पुरंदर विठलने मारो श्री पुरंदर विठलने मारो पारय वेंकटरमण भाग्यदायिने पारय वेंकटरमण भाग्यदायिने पारो विश्वं हरणे मारो पारो विश्वं हरणे मारो भक्तर सरहुमने मारो पारो विश्वं हरणे मारो भक्तर सरहुमने मारो पारया वेंकटरमण पारया वेंकटरमण पारया वेंकटरमण भाग्यदायिने
विनाव्यङ्कटेशं ननाथो ननाथः सदा व्यङ्कटेशं स्मरामि स्मरामि हरे व्यङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ